श्री दुर्गायै नमः। श्री दुर्गाष्टोत्तर शतनाम स्तोत्रम्। ईश्वर उवाच शतनाम प्रवक्ष्यामि शृणुस्व कमलानने। यस्य प्रसादमात्रेण दुर्गा प्रीता भवेत् सते। ॐ सते साध्वी भवप्रीता भवानी भवमोचनी। आर्या दुर्गा जया चाद्या त्रिनेत्रा शूलधारिणी। पिनाकधारिणी चित्रा चण्डघण्टा महातपाः। मनोबुद्धिरहंकार चित्तरूपा चिताचितिः। सर्वमंत्रमयी सत्ता सत्यानंद स्वरूपिणी। अनंता भाविनी भाव्या भव्या भव्या सदा गतिः। सांभवे देवमाता च चिंतारत्न प्रिया सदा। सर्वविद्या दक्षकन्या दक्ष यज्ञ विनाशिनी। अपर्णानेकवर्णा च पाटला पाटलावती। पट्टांबर परिधाना कलमंजीर रंजिनी। अमेय विक्रमा क्रूरा सुंदरे सुरसुंदरे। वनदुर्गा च मातंगे मतंगा मुनिपूजिता। ब्राह्मी माहेश्वरी चैन्द्रे कौमारी वैष्णवी तथा। चामुंडा चैव वाराही लक्ष्मीश्च पुरुषाकृतिः। विमलोत्कर्षिणी ज्ञान क्रिया नित्या च बुद्धिदा। बहुला बहुल प्रेमा सर्ववाहन वाहना। निशुंभ शुंभ हननी महिषासुरमर्दिनी। मधुकैटभहन्त्री च चण्डमुण्ड विनाशिनी। सर्वासुर विनाशा च सर्वदानवघातिनी। सर्वशास्त्रमयी सत्या सर्वास्त्रधारिणी तथा। अनेक शस्त्रहस्ता च अनेकास्त्रस्य धारिणी। कुमारी चैककन्या च कैशोरी युवती यतिः। अप्रौढा चैव प्रौढा च वृद्धमाता बलप्रदा। महोदरी मुक्तकेशी घोररूपा महाबला। अग्निज्वाला रौद्रमुखी कालरात्रिस्तपस्विनी। नारायणी भद्रकाली विष्णुमाया जलोदरी। शिवदूती कराली च अनंता परमेश्वरी। कात्यायनी च सावित्री प्रत्यक्षा ब्रह्मवादिनी। यइदं प्रपठेन्नित्यं दुर्गा नाम शताष्टकं। नासाध्यं विद्यते देवे त्रिषु लोकेषु पार्वती। धनं धान्यं श्रुतं जायां हयं हस्तिनमेव च। चतुर्वर्गं तथा शान्ति लभेन्मुक्तिं च शाश्वतीम्। कुमारीं पूजयित्वा तु ध्यात्वा देवीं सुरेश्वरीं। पूजयेत् परया भक्त्या पठेन्नाम शताष्टकं। तस्य सिद्धिर्भवेद्देवे सर्वैः सुरवरैरपि। राजानो दासदां यान्ते राज्यश्रियमवाप्नुयात्। गोरोचनालक्तककुङ्कुमेन सिन्दूरकर्पूरमधुत्रयेण। विलिख्य यन्त्रं विधिना विधिज्ञो भवेत् सदा धारयते पुरारिः। भौमावास्यानि सामग्रे चन्द्रे शतविशां गति। विलिख्य प्रपठेत् स्तोत्रं स भवेत् सम्पदां पदम्। ओम श्री विश्वशारदंद्रे दुर्गाष्टोत्तर शतनाम स्तोत्रम शुभम। ओम अथ दिव्यः कवचं मार्कण्डेय उवाच। ओम यद्गुह्यं परमं लोके सर्वरक्षाकरं नृणां। यन्यकस्यचिदाख्यातं तन्मे ब्रूहि पितामह। ब्रह्मोवाच अस्ति गुह्यतमं विप्र सर्वभूतोपकारकं। दिव्यास्तु कवचं पुण्यं तच्छृणुस्व महामुने। प्रथमं शैलपुत्री च द्वितीयं ब्रह्मचारिणी। तृतीयं चन्द्रघण्टेति कूष्माण्डेति चतुर्थकं। पंचमं स्कंदमातेति षष्ठं कात्यायनीति च। सप्तमं कालरात्रेति महागौरीति चाष्टमं।
नवमं सिद्धिदात्री च नवदुर्गाः प्रकीर्तिताः। उक्तान्येतानि नामानि ब्रह्मणैव महात्मना अग्निना दह्यमानस्तु शत्रुमध्ये गतो रणे विषमे दुर्गमे चैव भयार्ताः शरणं गताः न तेषां जायते किञ्चिदशुभं रणसङ्कटे नापदं तस्य पश्यामि शोकदुःखभयं नहि यस्तु भक्त्या स्मृता नूनं तेषां वृद्धिः प्रजायते ये त्वां स्मरन्ति देवेशे रक्षसे तान्न संशयः प्रेतसंस्थातु चामुण्डा वाराही महिषासना ऐन्द्री गजसमारूढा वैष्णवी गरुडासना माहेश्वरी वृषारूढा कौमारी शिखिवाहना लक्ष्मीः पद्मासना देवी पद्महस्ता हरिप्रिया श्वेतरूपधरा देवी ईश्वरी वृषवाहना ब्राह्मी हंससमारूढा सर्वाभरणभूषिता इत्येता मातरः सर्वाः सर्वयोगसमन्विताः नानावर्णशोभाढ्या नानारत्नोपशोभिताः दृश्यन्ते रथमारूढा दिव्यः क्रोधसमाकुलाः शङ्खं चक्रं गदां शक्तिं हलं च मुशलायुधं खेटकं तोमरं चैव परशुं पाशमेव च कुन्तायुधं त्रिशूलं च सार्ङ्गमायुधमुत्तमं दैत्यानां देहनाशाय भक्तानामभयाय च धारयन्त्यायुधानि तं देवानां च हिताय वै नमस्तेस्तु महारौद्रे महाघोरपराक्रमे महाबले महोत्साहे महाभयविनाशिनी त्राहि मां देवि दुष्प्रेक्षे शत्रूणां भयवर्धिनी प्राच्यां रक्षतु मामैन्द्रे आग्नेयाम् अग्निदेवता दक्षिणेवत वाराहे नैऋत्यां खड्गधारिणे प्रतीच्यां वारुणे रसेद्वायव्यां मृगवाहिनी उदीच्यां पातु कौमारी ऐशान्यं शूलधारिणे ऊर्ध्वं ब्रह्माणि मे रक्षे ततस्ताद् वैष्णवी तदा एवं दश दिशो रक्षे चामुण्डा शववाहना जया मे चाग्रता पादो विजया पादपृष्ठदा अजिता वामपार्श्वे तो दक्षिणे चापराजिता शिखामुद्योतिनी रक्षेदुमा मूर्ध्नि व्यवस्थिता मालाधरे ललाटे च भ्रुवौ रक्षेद यशस्विनी त्रिनेत्रा च भ्रुवोर्मध्ये यमघण्टा च नासिके शङ्खिनी चक्षुषोर्मध्ये श्रोत्रयोर्द्वारभाषिनी कपोलौ कालिका रक्षेत् कर्णमूले तु साङ्करे नासिकायां सुगन्धा च उत्तरोष्ठे च चर्चिका अधरे चामृतकला जिह्वायां च सरस्वती दन्तान् रक्षतु कौमारे कण्ठदेशे तु चण्डिका घण्टिकां छिद्रघण्टा च महामाया च तालुके कामाक्षी चिबुकं रक्षेत् वाचं मे सर्वमङ्गला ग्रीवायां भद्रकाली च पृष्ठवंशे धनुर्धरे नीलग्रीवा बहि कण्ठे नलिकां नलकूबरे स्कन्धयोः खड्गिनी रक्षेत् बाहू मे वज्रधारिणे हस्तयोर्दण्डिनी रक्षेदम्बिका चाङ्गुलीषु च नखान् शूलेश्वरे रक्षेत् कुक्षौ रक्षेत् कुलेश्वरे स्तनौ रक्षेन् महादेवी मनः शोकविनाशिनी हृदये ललिता देवी उदरे शूलधारिणी नाभौ च कामिनी रक्षेत् गुह्यं गुह्येश्वरी तथा पूतना कामिका मेढ्रं गुदे महिषवाहिनी कट्यां भगवते रक्षेत् जानुनी विन्ध्यवासिनी जङ्घे महाबला रक्षेत् सर्वकामप्रदायिनी गुल्फयोर्नारसिंही च पादपृष्ठे तु तैजसे पादाङ्गुलीषु श्रीरक्षेत् पादाधस्थलवासिनी नखान्दंश्चाकराले च केशां शैवोर्धकेशिनी रोमकूपेषु कौबेरे त्वचं वागेश्वरी तदा रक्तमज्जावसा मांसान्यस्थिमेदांसि पार्वती अन्त्राणि कालरात्रिश्च पित्तं च मुकुटेश्वरी पद्मावती पद्मकोशे कफे चूडामणिस्तथा ज्वालामुखे नखज्वाला मवेद्या सर्वसन्दिशो शुक्रं ब्रह्माणि मे रक्षेत्
छायां छत्रेश्वरी तथा अहंकारं मनोबुद्धिं रक्षेन्मे धर्मधारिणे प्राणापानौ तथा व्यानम् उदानं च समानकं वज्रहस्ता च मे रक्षेत् प्राणं कल्याणशोभना रसे रूपे च गन्धे च शब्दे स्पर्शे च योगिनी सत्वं रजस्तमश्चैव रक्षेन्नारायणी सदा आयु रक्षतु वाराही धर्मं रक्षतु वैष्णवी यशः कीर्तिं च लक्ष्मीं च धनं विद्यां च चक्रिणे गोत्रमिन्द्राणि मे रक्षेत् पशून् मे रक्ष चण्डिके पुत्रान् रक्षेन् महालक्ष्मीर्भार्यां रक्षतु भैरवी पन्थानं शुभधा रक्षेन् मार्गं क्षेमकरी तथा राजद्वारे महालक्ष्मीर्विजया सर्वतः स्थिता रक्षाहीनं तु यस्थानं वर्जितं कवचेन तो तत्सर्वं रक्ष मे देवी जयन्ते पापनाशिनी पदमेकं न गच्छेत्तु यदिच्छेच्छुभमात्मनः कवचेनावृतो नित्यं यत्र यत्र एव गच्छति तत्र तत्रार्थलाभश्च विजयः सार्वकामिकः यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चितं परमैश्वर्यमतुलं प्राप्स्यते भूतले पुमान् निर्भयो जायते मर्त्यः संग्रामे स्वपराजितः त्रैलोक्ये तु भवेत् पूज्यः कवचेनावृतः पुमान् इदं तु दिव्यः कवचं देवानामपि दुर्लभं यः पठेत् प्रयतो नित्यं त्रिसन्ध्यं श्रद्धयान्वितः दैवी कला भवेत् तस्य त्रैलोक्येष्वपराजितः जीवेद् वर्षशतं साग्रमपमृत्यो विवर्जितः नश्यन्ति व्याधयः सर्वे लूता विस्फोटकादयः स्थावरं जङ्गमं चैव कृत्रिमं चापि यद्विषम् अविचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले भूचराः खेचराश्चैव जलजाश्चोपदेशिकाः सहजा कुलजा माला डाकिनी शाकिनी तथा अन्तरिक्षचरा घोरा डाकिन्यश्च महाबलाः ग्रहभूतपिशाचाश्च यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेतालाः कुष्माण्डा भैरवादयः नश्यन्ति दर्शनात् तस्य कवचेरिति संस्थिते मानोन्नतिर्भवेत् राज्ञस्तेजो वृद्धिकरं परं यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले जपे सप्तशतीं चण्डीं कृत्वा तु कवचं पुरा यावद् भूमण्डलं धत्ते सशैलवनकाननं तावत् तिष्ठति मेदिन्यां सन्तति पुत्रपौत्रिके देहान्ते परमं स्थानं यत्सुरैरपि दुर्लभं प्राप्नोति पुरुषो नित्यं महामाया प्रसादतः लभते परमं रूपं शिवेन सह मोदते ॐ दिव्यः कवचं शुभम् अथार्गलास्तोत्रम् ॐ नमश्चण्डिकायै मार्कण्डेय उवाच ॐ जयन्ती मङ्गला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोऽस्तुते जय त्वं देवी चामुण्डे जय भूतार्तिहारिणे जय सर्वगते देवी कालरात्रे नमोऽस्तुते मधुकैटभ विद्रावे विधात्रे वरदे नमः रूपं देहे जयं देहे यशो देहे द्विषो जहे महिषासुरनिर्णाशे भक्तानां सुखदे नमः रूपं देहे जयं देहे यशो देहे द्विषो जहे रक्तबीजवदे देवे चण्डमुण्डविनाशिनी रूपं देहे जयं देहे यशो देहे द्विषो जहे शुम्भस्यैव निशुम्भस्य धूम्राक्षस्य च मर्दिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि वन्दिताङ्घ्रे युगे देवे सर्वसौभाग्यदायिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि अचिन्त्यरूपचरिते सर्वशत्रुविनाशिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि
न तेभ्यः सर्वदा भक्त्या चण्डिके दुरितापहे रूपं देहि जयं देहि यशो देहि दुषो जहि स्तुवद्भ्यो भक्तिपूर्वं त्वां चण्डिके व्याधिनाशिनी रूपं देहि जयं देहि यशो देहि दुषो जहि चण्डिके सततं ये त्वामर्चयन्ति ह भक्तितः रूपं देहि जयं देहि यशो देहि दुषो जहि देहि सौभाग्यमारोग्यं देहि मे परमं सुखं रूपं देहि जयं देहि यशो देहि दुषो जहि विधेहि द्विषदां नाशं विधेहि बलमुच्चकैः रूपं देहि जयं देहि यशो देहि दुषो जहि विधेहि देवि कल्याणं विधेहि परमां श्रियं रूपं देहि जयं देहि यशो देहि दुषो जहि सुरासुरशिरो रत्नानिकृष्टचरणिम्बिके रूपं देहि जयं देहि यशो देहि दुषो जहि विद्यावन्तं यशस्वन्तं लक्ष्मीवन्तं जनं कुरु रूपं देहि जयं देहि यशो देहि दुषो जहि प्रचण्ड दैत्यदर्पग्ने चण्डिके प्रणताय मे रूपं देहि जयं देहि यशो देहि दुषो जहि चतुर्भुजे चतुर्वक्त्र संस्तुते परमेश्वरे रूपं देहि जयं देहि यशो देहि दुषो जहि कृष्णेन संस्तुते देवी सस्वद्भक्त्या सदाम्बिके रूपं देहि जयं देहि यशो देहि दुषो जहि हिमाचलसुतानाथ संस्तुते परमेश्वरे रूपं देहि जयं देहि यशो देहि दुषो जहि इंद्राणीपति सद्भाव पूजिते परमेश्वरे रूपं देहि जयं देहि यशो देहि दुषो जहि देवी प्रचंड दुर्दंड दैत्यदर्प विनाशिनी रूपं देहि जयं देहि यशो देहि दुषो जहि देवी भक्तजनोत्थाम दत्तानन्दोदयिम्बिके रूपं देहि जयं देहि यशो देहि दुषो जहि पत्नीं मनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार सागरस्य कुलोद्भवाम् इदं स्तोत्रं पठित्वा तु महास्तोत्रं पठेन्नरः स तु सप्तशती संख्या वरमाप्नोति सम्पदाम् ओम दिव्या अर्गला स्तोत्रं शुभं कीलकम् ओम नमश्चण्डिकायै मार्कण्डेय उवाच ओम विशुद्ध ज्ञानदेहाय त्रिवेदी दिव्यचक्षुषे श्रेयः प्राप्तिनिमित्ताय नमः सोमार्धधारिणे सर्वमेतद्विजानीयान् मन्त्राणामविकीलकम् सोऽपि क्षेममवाप्नोति सततं जाप्य तत्परः सिद्ध्यन्त्युच्चाटनादीनि वस्तूनि सकलान्यपि एतेन स्तुवतां देवी स्तोत्रमात्रेण सिद्ध्यति न मन्त्रो नौषधं तत्र न किञ्चिदपि विद्यते विना जाप्येन सिद्ध्येत सर्वमुच्चाटनादिकं समग्राण्यपि सिद्ध्यन्ति लोकसङ्गामिमां हरः कृत्वा निमन्त्रयामास सर्वमेवमिदं शुभं स्तोत्रं वै चण्डिकायास्तु तच्च गुप्तं चकारशः समाप्तिर्न च पुण्यस्य तां यथावन्नियन्त्रणां सोऽपि क्षेममवाप्नोति सर्वमेवं न संशयः कृष्णायां वा चतुर्दश्यामष्टम्यां वा समाहितः ददाति प्रतिगृह्णाति नान्यथैषा प्रसीदति इत्थं रूपेण कीलेन महादेवेन कीलितं यो निष्किलां विदायैनां नित्यं जपति संस्फुटं ससिद्धः सगणः सोऽपि गन्धर्वो जायते नरः न चैवाप्यटतस्तस्य भयं क्वापीह जायते नापमृत्युवशं याते मृतो मोक्षमवाप्नुयात् ज्ञात्वा प्रारभ्य कुर्वीत न कुर्वाणो विनश्यति ततो ज्ञात्वैव सम्पन्नमिदं प्रारभ्यते बुधैः सौभाग्यादि च यत्किञ्चित् दृश्यते ललनाजने तत्सर्वं तत्प्रसादेन तेन जाप्यमिदं शुभं शनैस्तु जाप्यमानेऽस्मिन्
स्तोत्रे सम्पतिरुच्चकैः भवत्येव समग्रापे तदा प्रारभ्यमेव तत् ऐश्वर्यं यत्प्रसादेन सौभाग्यारोग्यसम्पदः शत्रुहानिः परो मोक्षः स्तूयते सा न किं जनैः ॐ दिव्यः कीलकस्तोत्रं शुभम्। चरित्र मात्रै छ, लीला मात्रै छ, देवीको स्तुति छ, लीला छ, राक्षसहरूको वध गर्नुहुन्छ त्यही मात्र। ओम श्री दुर्गायै नमः। अथ श्री दुर्गा सप्तशती प्रथमोऽध्यायः। ध्यानम्। ओम खड्गं चक्रगदेषु चापपरिघान् शूलम्बुशुण्डिं शिरः शङ्खं सन्ददतिं करैस्त्रिनयनां सर्वाङ्गभूषावृतां नीलास्मद्युतिमास्य पाददशकां सेवे महाकालिकां यामस्तौत्स्वपिते हरौ कमलजो हन्तुं मधुं कैटवम्। ओम नमश्चण्डिकायै। ओम ऐं मार्कण्डेय उवाच सावर्णि सूर्यतनयो यो मनुः कथ्यतेष्टमः निशामय तदुत्पत्तिं विस्तराद् गदतो मम महामायानुभावेन यथा मन्वन्तराधिपः स बभूव महाभागः सावर्णिस्तनयो रवेः स्वारोचिसेन्दरे पूर्वं चैत्रवंशसमुद्भवः सुरथो नाम राजाभूत् समस्ते क्षितिमण्डले तस्य पालयतः सम्यक् प्रजः पुत्राणि वौरशान् बभूवुः शत्रवो भूपाः कोलाविध्वंसिनस्तदा तस्य तैरभवद्युद्धमतिप्रबलदण्डिनः न्यूनैरपि शतर्युद्धे कोलाविध्वंसिभिर्जितः ततः स्वपुरमायातो निजदेशाधिपोऽभवत् आक्रान्तः स महाभागस्तैस्तदा प्रबलारिभिः अमात्यैर्बलिभिर्दुष्टैर्दुर्बलस्य दुरात्मभिः कोशो बलं चापहृतं तत्रापि शोभुरे ततः ततो मृगयव्याजेन ऋतस्वाम्यः स भूपतिः एकाकी हयमारुह्य जगाम गहनं वनं सतत्राश्रममद्राचे द्विजवर्यस्य मेधसः प्रशान्तश्वापदाकीर्णं मुनिशिष्योपशोभितम् तस्थौ कञ्चित् सकालं च मुनिना तेन सत्कृतः इतश्चेतस्य विचरंस्तस्मिन् मुनिवराश्रमे स्वचिन्तयत् तदा तत्र ममत्वाकृष्टचेतनः मत्पूर्वै पालितं पूर्वं मया हीनं पुरमितत् मद्वृत्तैस्तैर्सद्वृत्तैर्धर्मतः पाल्यते न वा न जाने स प्रधानो मे शूरहस्ते सदा मदा मम वैरिवशं यातः कान्भोगानुपलप्स्यते ये ममानुगता नित्यं प्रसादाधनभो जनैः अनुवृत्तिं ध्रुवं तेद्य कुर्वन्त्यन्यमहीवृताम् असम्यग्व्ययशीलैस्तैः कुर्वद्भिः सततं व्ययं सञ्चितः सोऽति दुःखेन क्षयं कोशो गमिष्यति एतच्चान्यच्च सततं चिन्तयामास पार्थिवः तत्र विप्राश्रमाभ्यासे वैश्यमेकं ददर्शसः सपृष्टस्तेन कस्तम्भो हेतुश्चागमनेत्रकः शशोक इव कस्मात् त्वं दुर्मना इव लक्ष्यसे इत्याकर्ण्य वचस्तस्य भूपतिः प्रणयोदितं प्रत्युवाच सतं वैश्यः प्रश्रयावनतो नृपम् वैश्य उवाच समाधिर्नाम वैश्योऽहमुत्पन्नो धनिनां कुले पुत्रदारैर्निरस्तश्च धनलोभाद साधुभिः विहीनश्च धनैर्दारैः पुत्रैरादाय मे धनं वनमभ्यागतो दुःखे निरस्तश्चाप्तबन्धुभिः सोऽहं न वेद्मि पुत्राणां कुशलात्मिकां प्रवृत्तिं स्वजनानां च दाराणां चात्र संस्थितः किं नु तेषां गृहे क्षेममक्षेमं किं नु साम्प्रतं कथं ते किं नु सद्वृत्ता दुर्वृत्ताः किं नु मे सुताः राजोवाच यन्निरस्तो भवान् लुब्धैः पुत्रदारादिभिर्धनैः तेषु किं भवतः स्नेहः मनोबध्नाति मानसम् वैश्य उवाच एवमेतद् यथा प्राह भवान् अस्मद्गतं वचः किं करोमि न बध्नाति मम निष्ठुरतां मनः यहि सन्त्यज्य पितृस्नेहं
धनलुब्धैर्निराकृतः पतिस्वजनहार्दं च हार्दिते स्वेव मे मनः किमेतन्नाभिजानामि जानन्नपि महामते यत्प्रेम प्रवणं चित्तं विगुणेष्वभिबन्धुषु तेषां कृते मे निःश्वासो दौर्मनस्यं च जायते करोमि किं यन्न मनस्ति स्वप्रीतिषु निष्ठुरं मार्कण्डेय उवाच ततस्तौ सहितौ विप्र तं मुनिं समुपस्थितौ समाधिर्नाम वैश्योऽसौ स च पार्थिवसत्तमः कृत्वा तुतौ यथा न्यायं यथार्हं तेन संविदम् उपवेष्टौ कथा काश्चित् चक्रतुर्वैश्य पार्थिवौ राजोवाच भगवन् स्वामहं भ्रष्टो मिच्छामेकं वदस्व तत् दुःखाय यन्मे मनसः स्वचित्ता यत्तथां विना मम त्वं गतराज्यस्य राज्याङ्गेष्वखिलेष्वपि जानतोऽपि यथाज्ञस्य किमेतन्मुनिषत्तमा अयं च निकृतः पुत्रैर्दारे वृत्तैस्तथोज्जितः स्वजनेन च संत्यक्तस्तेषु हार्दे तथाप्यते एवमेष तथाहं च द्वावप्यत्यन्तदुःखितो दृष्टदोषेऽपि विषये मम त्वाकृष्टमानसो तत्किमेतन्महाभाग यन्वोः ज्ञानिनोरपि ममास्य च भवत्येषा विवेकान्धस्य मूढता ऋषिरुवाच ज्ञानमस्ति समस्तस्य जन्तोर्विषयगोचरे विषयश्च महाभाग याति चैवं पृथक् पृथक् दिवान्धाः प्राणिनः केचिद्रात्राबन्धास्तथा परे केचिद्दिवा तथा रात्रौ प्राणिनस्तुल्यदृष्टयः ज्ञानिनो मनुजा सत्यं किं तु तेन हि केवलं यतो हि ज्ञानिनः सर्वे पशुपक्षी मृगादयः ज्ञानं च तन्मनुष्याणां यत्तेषां मृगपक्षिणां मनुष्याणां च यत्तेषां तुल्यमन्यत् तथोभयोः ज्ञानेऽपि सति पश्यैतान् पतङ्गान् झावचञ्चुषु कड़मोक्षादृतान् मोहात् पीड्यमानानपि क्षुधा मानुषा मनुजव्याघ्र सा विलासा सुतान् प्रति लोभात् प्रत्युपकाराय नन्वेतान् किं न पश्यसि तथापि ममतावर्ते मोहगर्ते निपातिताः महामाया प्रभावेण संसारस्थितिकारिणा तन्नात्र विस्मयः कार्यो योगनिद्रा जगत्पतेः महामाया हरिश्चैषा तया सम्मोह्यते जगत् ज्ञानिनामपि चेतांशे देवे भगवती सा बलादाकृष्य मोहाय महामाया प्रयच्छते तया विसृज्यते विश्वं जगदेतच्चराचरम् सैषा प्रसन्ना वरदा नृणां भवति मुक्तये सा विद्या परमा मुक्तिर्हेतुभूता सनातनी संसारबन्धहेतुश्च सैव सर्वेश्वरेश्वरी राजोवाच भगवन् का हि सा देवी महामायेति यां भवान् ब्रवीति कथमुत्पन्ना सा कर्मास्याश्च किं द्विज यत्प्रभावा च सा देवी यत्स्वरूपा यदुद्भवा तत्सर्वं श्रोतुमिच्छामि त्वत्तो ब्रह्मविदाम्बर ऋषिरुवाच नित्यैव सा जगन्मूर्तिस्तया सर्वमिदं तदं तथापि तत्समुत्पत्तिर्बहुधा श्रूयतां मम देवानां कार्यसिद्ध्यर्थमाविर्भवति सा यदा उत्पन्नेति तदा लोके सा नित्याप्य विधीयते योगनिद्रां यदा विष्णुर्जगत्ते कारणविकृते आस्तीर्यसे समवजत् कल्पान्ते भगवान् प्रभो तदा द्वावशुरौ गौरौ विख्यातौ मधुकैटभौ विष्णुकर्णमलोद्भूतौ हन्तुं ब्रह्माणमुद्यतौ सनाभि कमले विष्णोः स्थितो ब्रह्मा प्रजापतिः दृष्ट्वा तावशुरौ चोग्रौ प्रक्षुब्धं च जनार्दनं तुष्टाव योगनिद्रां तामेकाग्रहृदयस्थिता विबोधनार्थाय हरेर्हरिनेत्रकृतालयां विश्वेश्वरीं जगद्धात्रीं स्थितिसंहारकारिणीं निद्रां भगवतीं विष्णोरतुलां तेजसः प्रभो ब्रह्मोवाच त्वं स्वाहा त्वं सदा त्वं हि वषट्कारः स्वरात्मिका सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्या यानुच्चार्या विशेषतः त्वमेव सन्ध्या सावित्री त्वं देवी जननी परा त्वयैतद्धार्यते विश्वं त्वयैतत्सृज्यते जगत्
त्वयैतत्पाल्यते देवे त्वमत्स्यन्ते च सर्वदा विसृष्टौ सृष्टिरूपा त्वं स्थितिरूपा च पालने तदा समृद्धिरूपान्ते जगतोऽस्य जगन्मये महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवति महादेवे महासुरे प्रकृतिस्त्वं च सर्वस्य गुणत्रय विभाविनी कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा त्वं श्रेस्त्वं ईश्वरे त्वं ह्रेस्त्वं बुद्धिर्बोधलक्षणा लज्जापुष्टिस्तदा तुष्टिस्त्वं शान्तिः शान्तिरेव च खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तदा संगिनी चापिनी बाणवशुण्डी परिगायुधा सौम्या सौम्यतरा शेष सौम्यभ्यस्त्वति सुन्दरी परापराणां परमा त्वमेव परमेश्वरी यच्च किञ्चित् क्वचित् वस्तु सदसद्वाखिलात्मिके तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयसे तदा यया त्वया जगत्स्रष्टा जगत्पात्यत्यो जगत् शोभिनिद्रावशं नीता कस्त्वं स्तोतुमिहेश्वरः विष्णुः शरीरग्रहणमहमीशान एव च कारितास्ते यतोतस्त्वं कस्तोतुं शक्तिमान् भवेत् सा त्वमित्थं प्रभावैश्वैरुदारैर्देवि संस्तुता मोहयैतौ दुराधर्षावशुरौ मधुकैटभौ प्रबोधं च जगत्स्वामी नियतामच्युतो लघो बोधश्च क्रियतामस्य हन्तुमेतौ महासुरौ ऋषिरुवाच एवं स्तुता तदा देवी तामसे तत्र वेधसा विष्णोः प्रबोधनार्थाय निहन्तुं मधुकैटभौ नेत्रास्य नासिका बाहो हृदये व्यस्तथोरसः निर्गम्य दर्शने तस्थौ ब्रह्मणो व्यक्तजन्मनः उत्तस्थौ च जगन्नाथस्तया मुक्तो जनार्दनः एकार्णवे हि शयनात् तदा स ददृशे च तौ मधुकैटभो दुरात्मानावतिवीर्यपराक्रमो क्रोधरक्ते छडावत्तुं ब्रह्माणं जनितोद्यमो समुत्थाय तदस्ताभ्यां युयुधे भगवान् हरे पञ्चवर्षसहस्राणि बाहु प्रहरणो विभो तावप्यतिबलोन्मत्तौ महामाया विमोहितौ उक्तवन्तौ वरुस्मत्तो व्रियतामिति केशवम् श्रीभगवानुवाच भवेतामद्य मे तुष्टौ मम वद्यावुभावपि किमन्येन वरेणात्र एतावद्धीवृतं मम ऋषिरुवाच वञ्चिताभ्यामिति तदा सर्वमापोमयं जगत् विलोक्यताभ्यां गदितो भगवान् कमलेक्षणः आवां जहीन यत्रोर्वे सलिलेन परिप्लुता ऋषिरुवाच तदेत्युक्त्वा भगवता शङ्खचक्रगदावृता कृत्वा चक्रेण वैच्छिन्ने जघने शिरसि तयोः एवमेषा समुत्पन्ना ब्रह्मणा संस्तुता स्वयं प्रभावमस्य दिव्यास्तु भूयः शृणु ते ऐं ॐ श्रीमार्कण्डेयपुराणे शावर्णिके मन्वन्तरे देवी महात्म्ये नाम प्रथमः द्वितीयोऽध्यायः ध्यानम् ॐ अच्छस्रक्परशुं गदे सुकुलिशं पद्मं धनुष्कुण्डिकां दण्डं शक्तिमसिं च चर्मजलजं घण्टां सुराभाजनं शूलं पाशसुदर्शने च दधतिं हस्तैः प्रसन्नाननां सेवे सैरिभमर्दिनीमिह महालक्ष्मीं सरोजस्थिताम् ॐ ह्रीं ऋषिरुवाच देवासुरमबुद्युद्धं पूर्णमब्धशतं पुरा महिषेसुराणामधिपे देवानां च पुरन्दरे तत्रासुरैर्महावीर्यैर्देवसैन्यं पराजितं जित्वा च सकलान् देवान् इन्द्रो पुन्महिषासुर तदा पराजिता देवाः पद्मयोनिं प्रजापतिं पुरस्कृत्य गतास्तत्र यत्रेष गरुडध्वजौ यथावृत्तं तयोस्तद्वन्महिषासुरचेष्टितं त्रिदशः कथयामासुरदेवाभिभवविस्तरं सूर्येन्द्राग्निनिलिन्दूनां यमस्य वरुडस्य च अन्येषां चाधिकारान् स स्वयमेवाधितिष्ठति स्वर्गान् निराकृताः सर्वे तेन देवगणा भुवि विचरन्ति यथा मर्त्या महिषेण दुरात्मना एतद्वः कथितं सर्वममरारि विचेष्टितं
शरणं वा प्रपन्नास्मो वदस्तस्य विचिन्त्यताम् इत्थं निशम्य देवानां वचां श्रीमधुसूदन चकार कोपं शम्भुश्च भ्रुकुटिकुटिलाननौ ततोऽधिकोपपूर्णस्य चक्रिणो वदनात् तदा निश्चक्राम महत्तेजो ब्रह्मण शङ्करस्य च अन्येषां चैव देवानां शक्रादीनां शरीरतः निर्गतं सुमहत्तेजस्तच्चैकं समगच्छत अतीव तेजसा कूटं ज्वलन्तमिव पर्वतं ददृशुस्ते सुरास्तत्र ज्वालाव्याप्तदिगन्तरम् अतुलं तत्र तत्तेज सर्वदेव शरीरजम् एकस्थं तदपुन्नारे व्याप्तलोकत्रयं तुषा यदबुच्छाम्बवं तेजस्तेनाजायत तन्मुखं याम्येन चाभवन् केशा बाहवो विष्णुतेजसा सौम्येन स्तनयोर्युग्मं मध्यं चैन्द्रेण चाभवत् वारुणेन च जङ्घोरो नितम्बस्तेजसा भुवः ब्रह्मणस्तेजसा पादौ तदङ्गुल्योर्कतेजसा वसूनां च कराङ्गुल्यः कौबीरेण च नासिका तस्यास्तु दन्ताः सम्भूताः प्राजापत्येन तेजसा नयनत्रितयं जज्ञे तथा पावकतेजसा भ्रुवौ च सन्ध्ययोस्तेजा श्रवणावनिलस्य च अन्येषां चैव देवानां सम्भवस्तेजसां शिवा तदा समस्तदेवानां तेजोराशिसमुद्भवां तां विलोक्य मुदं प्रापो रमरामहिषार्दिताः शूलं शूलाद् विनिष्कृष्य ददौ तस्यै पिनाकदृक् चक्रं च दत्तवान् कृष्ण समुत्पाद्य स्वचक्रतः शङ्खं च वरुणः शक्तिं ददौ तस्यै हुतासनः मारुतो दत्तवान् शापं बाणपूर्णे तथेषुदे वज्रमिन्द्र समुत्पाद्य कुलिशादमराधिपः ददौ तस्यै सहस्राक्षो घण्टामैरावतात् गजात् कालदण्डाद्यमोदण्डं पाशं चाम्बुपतिर्ददौ प्रजापतिश्चाक्षमालां ददौ ब्रह्माकमण्डलुम् समस्तरोमकूपेषु निजरश्मीन् दिवाकरः कालश्च दत्तवान् खड्गं तस्याश्चर्म च निर्मलं क्षीरोदश्चामलं हारमदरे च तथाम्बरे चूडामणिं तथा दिव्यं कुण्डले कटकानि च अर्धचन्द्रं तथा शुभ्रं केयूरान् सर्वबाहुषु नूपुरो विमलौ तद्वद्ग्रैवेयकमनुत्तमम् अङ्गुलीयकरत्नानि समस्तास्वङ्गुलीषु च विश्वकर्मा ददौ तस्यै परशुं चाति निर्मलम् अस्त्राण्यनेकरूपाणि तथा वेद्यं च दंशनम् अम्लान् पङ्कजां मालां शिरस्योरसि चापराम् अददज्जलधिस्तस्यै पङ्कजं चादिशोभनम् हिमवान् वाहनं सिंहं रत्नानि विविधानि च ददाव शून्यं सुरया पानपात्रं धनादिवः शेषश्च सर्वनागेषु महामणिविभूषितं नागहारं ददौ तस्यै दत्तेयः पृथिवीमिमाम् अन्यैरपि सुरैर्देवी भूषणैरायुधैस्तथा सम्मानिताननादोच्चैः साट्टहासं मुहुर्मुहुः तस्यानादेन घोरेण कृष्णमापूरितं नवः अमायतादिमहता प्रतिशब्दो महानभूत् चक्षुः सकलालोका समुद्राश्च च कम्पे चचाल वसुधा चेलु सकलाश्च महेधरा जयति देवाश्च मुदा तामुचु सिंहवाहिनीं तुष्टवर्वनयश्चैनां भक्तिनम्रात्ममूर्तय दृष्ट्वा समस्तं संक्षुब्धं त्रैलोक्यममरारयः सन्नद्धाखिलसैन्यास्ते समुत्तस्थुरुदायुधाः आह किमेतदिति क्रोधा दाभाष्य महिषासुरः अव्यधावत तं शब्दमशेषैरसुरैर्वृतः सददर्श ततो देवीं व्याप्तलोकत्रयां तुषा पादाक्रान्त्यानतभुवं किरीटोल्लिखिताम्बरां क्षोभिताशेषपातालां तनुर्जानिष्वनेन तां दिशो भुजसहस्रेण समन्ताद्व्याप्य संस्थितां ततः प्रववृते युद्धं तया दिव्यासुरद्विषां शस्त्रास्त्रैर्बहुधा मुक्तैरादीपितदिगन्तरं महिषासुरसेनानीश्चक्षुराख्यो महासुरः यो योधे चामरश्चान्यश्चतुरङ्गबलान्वितः रथानामयुतैः षड्भिरुदग्राख्यो महासुरः अयुध्यतायुतानां च सहस्रेण महाहनो
पंचाशद्विश्वनियुतैरशिलोमा महासुरा अयुतानां सदै षड्वीरवास्कलो युयुधे रणे गजबाजि सहस्रौघैरनेकैः परिवारितः वृतो रथानां कोट्या च युद्धे तस्मिन्न युध्यत विडालाख्यो युतानां च पंचाशद्विरथायुतैः यो युधे संयुगे तत्र रथानां परिवारित अन्ये च तत्रायुतशो रथनागहयैर्वृताः यो युधो संयुगे दिव्या स तत्र महासुराः कोटिकोटिसहस्रैस्तु रथानां दन्दिनां तदा अयानां च वृतो युद्धे तत्रापुन्महिषासुरा तोमरैर्विन्दिपालैश्च शक्तिभिर्मुसलैस्तदा यो युधो संयुगे दिव्या खड्गैः परशुपट्टिशैः केचिच्च चिक्षिपुः शक्तिः केचित् पाशांस्तथा परे देवीं खड्गप्रहारैस्तु ते तां हन्तुं प्रचक्रमुः सापि देवी ततस्ताने शस्त्राण्यस्त्राणि चण्डिका लीलयैव प्रचिच्छेद निजशस्त्रास्त्रवर्षिणी अनायस्तानना देवी स्तूयमाना शुरर्षिभिः मुमोचासुरदेहेषु शस्त्राण्यस्त्राणि शेश्वरी सोऽपि क्रुद्धो दुदशटो दिव्यावाहनकेसरी चचारासुरसैन्येषु वनेष्विव हुतासन निःश्वासान् मुमुशेयांश्च युध्यमाना रणिम्बिका त एव सद्य सम्भूता गणाः शतसहस्रशः यो युधुस्ते परशुभिर्विन्दिपालासि पट्टिशैः नाशयन्तो सुरगणान् देवी शक्ति उपबृंहिताः अबाधयन्त पटान् गणाः सङ्घास्तथा परे मृदङ्गांश्च तथैवान्ये तस्मिन् युद्धमहोत्सवे ततो देवी त्रिशूलेन गदया शक्तिवृष्टिभिः खड्गादिभिश्च सदसो निजगान महासुरान् पातयामास चैवान्यान् घण्टास्वरविमोहितान् असुरान् भुवि पाशेन बद्ध्वा चान्यान् कर्षयत् केचिद्विधा कृतास्तेषणैः खड्गपातैस्तथा परे विपोथिता निपातेन गदया विविशेरते वेमुश्च केचिद्रुधिरं मुसलेन वृषं मताः केचिन्निपतिता भूमौ भिन्ना शूलेन वक्षसे निरन्तरा सरौघेण कृता केचिद्रणाजिरे सेनानुकारिण प्राणान् मुमुचुस्त्रीदशार्दनः केषाञ्चित् भावश्चिन्नाश्चिन्नग्रीवास्तथा परे शिरांशे पेतुरन्येषामन्ये मध्ये विदारिताः विच्छिन्नजङ्घास्त्वपरे पेतुरुर्व्यां महासुराः एकबाह्वचिचरणाः केचित् दिव्या द्विधा कृताः छिन्नेऽपि चान्ये शिरसे पतिताः पुनरुत्थिताः कबन्धा युयुधुर्दिव्या गृहीता परमायुधाः न ऋतुश्चापरे तत्र युद्धे तुर्यलयाश्रिताः कबन्धाश्छिन्नशिरसः खड्गशक्तिष्टिपाणयः तिष्ठतिष्ठेति भाषन्तो देवी मन्ये महासुराः पातितैरथनागाश्वैरसुरैश्च वसुन्धरा अगम्या साभवत्तत्र यत्राभूत्समहारणः शोणितौघा महानद्यः सद्यस्तत्र प्रशुश्रुवो मध्ये चासुरसैन्यस्य वारणासुरवाजिनां क्षणेन तन्महासैन्यमसुराणां दधाम्बिका निन्येक्षयं यथा वन्यस्त्रीडधारो महाचयं सतसिंहो महानाद मुसृजन्धुदकेसर शरीरेभ्यो मरारीणामसूनीव विचिन्वते दिव्यागणैस्ततस्तत्र कृतं युद्धं महासुरैः यथैषां तदसुरदेवः पुष्पवृष्टिमुचो दिवि ओं श्री मार्कण्डेय पुराणे शावर्णिके मन्वन्तरे देवी महात्म्ये नाम द्वितीयः अथ तृतीयोऽध्यायः उद्यतभानुसहस्रकान्तिमरुडक्षौ मां शिरोमालिकां रक्तालिप्तपयोधरां जपवटीं विद्यामवीतिम्बरम् हस्ताब्जैर्दधतीं त्रिनेत्रविदसद्वक्त्रारविन्दस्त्रियं देवीं बद्धहिमां सुरत्नमुकुटां वन्दे रविन्दस्थिताम् ओं ऋषिरुवाच निहन्यमानं तत्सैन्यमवलोक्य महासुर सेनानि शिक्षुरकोपाद्ययो योद्धुमदाम्बिकां सदेवीं सर्वर्षेण ववर्ष समरेशुरः यथा मेरुगृहे शृङ्गं तोयवर्षेण तोयदः तस्य चित्वा ततो देवी लीलयैव सरोत्करान् जघान तुरगान् बाणैर्यन्तारं चैव वाजिनां चिच्छेद च धनु सद्योधनं चाति समुच्छ्रितं विव्याध चैव गात्रेषु छिन्नधनुवानमाशुकैः
सच्छिन्न धन्वा विरथो हताशो हतसारथिः अभ्यधावत तां देवीं खड्गचर्मधरोऽसुरः सिंहमाहत्य खड्गेन तीक्ष्णधारेण मूर्धनि आजगानभुजे शव्ये देवीमप्यति वेगवान् तस्या खड्गो भुजं प्राप्य बभाल नृपनन्दन ततो जग्राह शूलं स कोपादरुढलोचनः चिक्षेप च ततस्ततो भद्रकाल्यां महासुरः जाज्वल्यमानं तेजोभिरविबिम्बमिवाम्बरात् दृष्ट्वा तदा पतच्छूलं देवे शूलममुञ्चत तच्छूलं सतदा तेन नीतं स च महासुरः अधेतस्मिन् महावीर्ये मयि सस्य च मोपदौ आजगाम गजारूढः सामरस्त्रेदसार्धन सोऽपि मुमोचाद दिव्यास्तामम्बिका द्रुतं हुङ्काराभिहतां भौमो पातयामास निष्प्रभां भग्नां शक्तिं निपतितां दृष्ट्वा क्रोधसमन्विता चिक्षेप चामरः शूलं बाणैस्तदपि साक्षिणा तदा सिंहसमुत्पत्य गजकुम्भान्तरे स्थितः बाहुयुद्धेन युयुधे तेनोच्चैश्रीदसारिणा युध्यमानो ततस्तौ तु तस्मानागान् महिं गतौ युयुधातेति संरब्धौ प्रहारैरतिदारुणैः ततो वेगात् खमुत्पत्य निपत्य च मृगारिणा करप्रहारेण शिरश्चामरस्य पृथक्कृतम् उदग्रशरणे दिव्याशिलावृक्षादिभिरहता तन्तमुष्टिदलैश्चैव करालस्य निपातिता देवी क्रुधा गदापादैश्वर्णयामास चोद्दतं वाष्कलं बिन्दिपालेन बाणैस्ताम्रदधान्तकम् उग्राशमुग्रवीर्यं च तथैव च महाहनं त्रिनेत्रा च त्रिशूलेन जगान परमेश्वरी बिडालस्यासिना कायात् पातयामास वैशिरा दुर्धरं दुर्मुखं चोभो शरैर्निन्नेयमक्षयम् एवं संचीयमाणे दुष्टसैन्ये महिषासुरा माहिषेण स्वरूपेण त्रासयामास तान् गणान् कांसितुण्डप्रहारेण कुरचेभैस्तथा परान् लाङ्गूलताडितांश्चान्यान् शृङ्गाभ्यां च विदारितान् वेगेन कांसितपरान् नादेन भ्रमणेन च निःश्वासपवनेनान्यान् पातयामास भूतले निपात्य प्रमथानेकमभ्यधावत सोऽसुरः सिंहं हन्तुं महादेव्याः कोपं चक्रे तदोऽम्बिका सोऽपि गोपान् महावीर्य पुरचूर्णमहीतल शृङ्गाभ्यां पर्वतानुच्चां शिक्षेप च ननाद च वेगभ्रमणविक्षुण्णा महीतस्य विशीर्यत लाङ्गूलेन हतश्चाब्दे प्लावयामास सर्वदा दुतशृङ्गविभिन्नाश खण्डं खण्डं ययोर्घनाः श्वासानिलास्ताः सदसो निपेतुर्नवशोचलाः इति क्रोधसमात्मातमापतन्तं महासुरं दृष्ट्वा सा चण्डिका कोपं तद्वधाय तदाकरोत् सा चित्वा तस्य वै पाशं तम्बबन्ध महासुरं तत्याज माहिषं रूपं शोभि बद्धो महामृधि तदा सिंहो भवत्सद्यो यावत् तस्याम्बिका शिरः छिनत्ति तावत् पुरुषः खड्गपाणिर्दृश्यत तदा एवासु पुरुषं देवे चिच्छेद सायकैः तं खड्गचर्मणा सार्धं तदा शोभुन्महागज करेण च महासिंहं तं च कर्षजगर्च च कर्षदस्तकरं देवी खड्गेन निरकृन्तत ततो महासुरो भूयो माहिषं वपुरास्थितः तथैव क्षोभयामास त्रैलोक्यं सचराचरं तदा क्रुद्धा जगन्माता चण्डिका पानमुत्तमं पपौ पुनः पुनश्चैव जासारुढलोचना ननर्द चासुरशोभि बलवीर्यमदुद्धतः भीषणाभ्यां च चिक्षेप चण्डिकां प्रतिभूधरान् सा च तान् प्रयतांस्तेन चूर्णयन्ति सरुत्करैः उवाच तं मदुद्धूत मुखरागाकुलाक्षरं देव्युवाच गर्ज गर्ज छडं मूढ मदो यावत् पिबाम्यहं मया त्वयि हते त्रैव गर्जिष्यन्त्याशु देवताः ऋषिरुवाच एवमुक्ता समुत्पत्य सारूढा तं महासुरं पादेनाक्रम्य कण्ठे च शूलेनैनमताडयत् तदा सोऽपि पुदाक्रान्तस्तया निजमुखात् ततः अर्धनिष्क्रान्त एवासीत् दिव्या वीर्येण संवृतः अर्धनिष्क्रान्त एवासौ युध्यमानो महासुरः तया महासिना दिव्या शिरश्चित्वा निपातितः ततो हाहाकृतं सर्वं दैत्यसैन्यं ननासदत् प्रहर्षं च परं जग्मुः सकला देवतागणाः
तुष्टुपुस्तां सुरादेवीं सह दिव्यैर्महर्षिभिः जगुर्गन्धर्वपतयो नृतुश्चाप्सरो गणाः। ओम श्री मार्कण्डेय पुराणे शावरणिके मन्वन्तरे देवी महात्म्ये नाम तृतीयः चतुर्थोऽध्यायः। ध्यानम्। ओम कालाभ्याभां कटाक्षैररिकुलवयदां मौलिबद्धेन्दुरेखां संघं चक्रं कृपाणं दृशकमपि करैरुद्वहन्तीं त्रिनेत्रां सिंहस्कन्धाधिरूढां त्रिभुवनमखिलं तेजसा पूरयन्तीं ध्यायेत् दुर्गां जयाख्यां धृतसपरिवृतां सेवितां सिद्धिकामयी। ओम ऋषिर्वाच सक्रादयः सुरगणा निहते दिवीर्ये तस्मिन् दुरात्मनि सुरारिवले च दिव्या तां तुष्टुवो प्रणति नम्रशिरोधरां सा वाग्भिः प्रहर्ष पुलकोद्गमचारुदेहा दिव्या यया तदमिदं जगदात्मशक्त्या निःशेषदेवगणशक्तिसमूहमूर्त्या तामम्बिकामखिलदेवमहर्षिपूज्यां भक्त्यानतास्म विदधातु शुभानिशानः यस्याः प्रभावमतुलं भगवान् अनन्तो ब्रह्मा हरश्च न हि वक्तुमलं बलं च सा चण्डिकाखिल जगत्परिपालनाय नाशाय चाशुभवयस्य मतिं करोतु या श्रीः स्वयं सुकृतिनां भवनेष्वलक्ष्मीः पापात्मनां कृतधियां हृदये सुबुद्धिः श्रद्धा सतां कुलजन प्रभवस्य लज्जा तां त्वां नतास्म परिपालय देवि विश्वं किं वर्णयाम तव रूपमचिन्त्यमेतत् किं चातिवीर्यमसुरक्षयकारि भूरि किं चाहवेषु चरितानि तवाद्भुतानि सर्वेषु देव्यसुरदेवगणादिकेषु हेतुः समस्तजगतां त्रिगुणापि दोषैर्न ज्ञायसे हरिहरादिभिरप्यपारा सर्वाश्रयाखिलमिदं जगदं सभूता मव्याकृता हि परमा प्रकृतिस्त्वमाद्या यस्याः समस्तसुरता समुदीरणेन तृप्तिं प्रयाति सकलेषु महेषु देवी स्वाहा शिवै पितृगणस्य च तृप्तिहेतु रुच्चार्यसे त्वमतैव जनैः स्वधा च या मुक्तिहेतुरविचिन्त्य महाव्रता त्वमभ्यस्य शेषु नियतेन्द्रियतत्त्वसारैः मोक्षार्थिभिर्मुनिभिरस्तसमस्तदोषैर्विद्यासि सा भगवते परमा हि देवी शब्दात्मिका सुविमलर्यजुषां निधाना मद्गीतरम्यपदपाठवतां च साम्नां देवी त्रये भगवते भवभावनाय वार्ता च सर्वजगतां परमार्तिहन्त्री मेधासि देवी विदिताखिलशास्त्रसारा दुर्गासि दुर्गभवसागरनौरसङ्गा श्रीकैटभारि हृदयैककृतादिवासा गौरी त्वमेव शशिमौलिकृतप्रतिष्ठा ईशस्वहा सममलं परिपूर्णचन्द्र बिम्बानुकारि कनकोत्तमकान्तिकान्तम् अत्यद्भुतं प्रहृतमातर्षा तथापि वक्त्रं विलोक्य सहसा महिषासुरेण दृष्ट्वा तु देवी कुपितं भ्रुकुटीकराल मुद्यच्छशाङ्कसदृशच्छवियन्न सद्यः प्राणान्मुमोच महिषस्तदतीव चित्रम् कैर्जीव्यते हि कुपितान्तकदर्शनेन देवी प्रसीद परमा भवति भवाय सद्यो विनाशयसि कोपवति कुलानि विज्ञातमेतदधुनैव यदस्तमेतन् नीतं बलं सुविपुलं महिषासुरस्य ते सम्मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गः धन्यास्त एव निवृतात्मजभृत्यदारा
येषां सदाभ्युदयदा भवति प्रसन्ना धर्म्याणि देवि सकलानि सदैव कर्म गण्यत्यादृतः प्रतिदिनं सुकृति करोति स्वर्गं प्रयाति च ततो भवति प्रसादात् लोकत्रये विफलदा ननु देवि तेन दुर्गे स्मृता हर्षिवीतिमशेषजन्तो स्वस्ति स्मृता मतिमतीव शुभां ददासि दारिद्र्य दुःख भयहारिणी का त्वदन्या सर्वोपकारकरणाय सदार्द्रचित्ता एभिर्हतैर्जगदुपैति सुखं तथैति कुर्वन्तु नाम नरकाय चिराय पापं संग्राम मृत्युमधिगम्य दिवं प्रयान्तु मत्वेति नो न महितान् विनिहंसि देवी दृष्ट्वैव किं न भवति प्रकरोति भस्मा सर्वासुरानरिषु यत्प्रैडोषि शस्त्रं लोकान् प्रयान्तु रिभवोऽपि हि शस्त्रपूता इत्थं मतिर्भवति तेष्वपि तेति साध्वी खड्गप्रभानिकरविस्फुरणैस्ततो ग्रहे शूलाग्रकान्तिनिवहेन दृशोऽसुराणां यन्नागता विलयमं सुमदिन्दुखण्ड योग्याननं तव विलोकयतां तदेतत् दुर्वृत्तवृत्तसमनं तव देवि शीलं रूपं तथैतदविचिन्त्यमतुल्यमन्यैः वीर्यं च हन्त्रिहृतदेव पराक्रमाणां वैरिस्वपि प्रकटितैव दया त्वयेत्थं केनोपमा भवतु तेस्य पराक्रमस्य रूपं च शत्रुभयकार्यतिहारिपुत्र चित्ते कृपा सबरनिष्ठुरता च दृष्टा त्वय्येव देवि वरदे भुवनत्रयेऽपि त्रैलोक्यमेतदखिलं रिपुनाशनेन त्रातं त्वया समरमूर्धनितेऽपि हत्वा नीतादिवं रिपुगणा भयमप्यपास्त मस्माकमुन्मदसुरारिभवं नमस्ते शूलेन पाहि नो देवी पाहि खड्गेन चाम्बिके दण्डास्वनेन नः पाहि चापजानिस्वनेन च प्राच्यां रक्ष प्रतीक्षां च चण्डिके रक्ष दक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्यां दधीश्वरे सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि चात्यर्थघोराणि तैरक्षास्मां तथा भुवम् खड्गशूलगदादीनि यानि चास्त्राणि तेऽम्बिके करपल्लवसङ्गीनि तैरस्मान् रक्ष सर्वतः ऋषिरुवाच एवं स्तुतासुरैर्दिव्यैः कुसुमैर्नन्दनोद्भवैः अर्चिता जगतां धात्री तथा गन्धानुलेपनैः भक्त्या समस्तैस्त्रिदशैर्दिव्यैर्धूपैस्तु दुर्विधा प्राह प्रसादसुमुखे समस्तान् प्रणतान् सुरान् देव्योवाच व्रियतां त्रिदशा सर्वे यदस्मत्तोऽभिवाञ्छितं देवा ऊचुः भगवत्या कृतं सर्वं न किञ्चिदवशिष्यते यदयं निहतः शत्रुरस्माकं महिषासुरः यदि चापि वरोदेयस्त्वयास्माकं महेश्वरी संस्मृता त्वं नो हिंसेथः परमापदः यस्समर्थ्यस्तवैरेभिस्त्वां स्तुष्यत्यमलानने तस्य वित्तरदिविव वैर्धनधारादिसम्पदां वृद्धये स्मत्प्रसन्ना त्वं भवेथा सर्वदाम्बिके ऋषिरुवाच इति प्रसादिता देवैर्जगतोऽर्थे तथात्मनः तथेत्युक्त्वा भद्रकाली बहुवान्तर्हिता नृपा इत्येतत्कथितं भूप सम्भूतासा यथा पुरा देवी देवशरीरेभ्यो जगत्त्रयहितैषिणी पुनश्च गौरीदेहात् सा समुद्भूता यथाभवत् वधाय दुष्टदैत्यानां तथा शुम्भनिशुम्भयोः रक्षणाय च लोकानां देवानाम् उपकारिणी तच्छृणुष्व मयाख्यातं यथा
श्री मार्कंडेय पुराणे शावरणिके मन्वन्तरे देवी महात्म्ये शक्रादि स्तुतिर्नाम चतुर्थः।